श्री महागणपति कवचम्। ओम अस्य श्री महागणपति मंत्र कवचस्य श्री शिव ऋषिः देवी गायत्री छंदः श्री महागणपतिर्देवता। ओम श्रीं ह्रीं क्लीं ग्लौं गं बीजानि गणपतये वरवरदेति शक्तिः सर्वजनम मे वसमानय स्वाहा कीलकम्। श्री महागणपति प्रसाद सिद्ध्यति जपे विनियोगः। ओम ओंकारो मे शिरः पातु श्रींकारः पातु भालकम्। ह्रीं बीजं मे ललाटे व्यात् क्लीं बीजं भ्रूयुगं मम। ग्लौं बीजं नेत्रयो पातु गं बीजं पातु नासिकां। गं बीजं मुखपद्मे व्यात् महासिद्धिफलप्रदम्। णकारो दन्तयोः पातु वकारो लम्बिकां मम। तकारः पातु मे तालुर् यकार ओष्ठयोर्मम। वकारः कण्ठदेशे व्यात् णकारश्चोपकण्ठके। द्वितीयस्तु वकारो मे हृदयं पातु सर्वदा। रकारस्तु द्वितीयो वै उभौ पार्श्वौ सदा मम। दकार उदरे पातु सकारो नाभिमण्डले। वरकारः पातु मे लिङ्गं जकारः पातु गुह्यके। नकारः पातु मे जङ्घे मेकारो जानयोर्द्वयोः। वकारः पातु मे गुल्फौ सकारः पादयोर्द्वयोः। माकारास्तु सदा पातु दक्षपादाङ्गुलीषु च। नकारस्तु सदा पातु वामपादाङ्गुलीषु च। यकारो मे सदा पातु दक्षपादतले तथा। स्वाकारो ब्रह्मरूपाख्यो वामपादतले तथा। हाकारः सर्वदा पातु सर्वांगे गणपः प्रभुः। पूर्वे मां पातु श्रीरुद्रः श्रीं ह्रीं क्लीं फट् कलाधरः। आग्नेयं मे सदा पातु ह्रीं श्रीं क्लीं लोकमोहन। दक्षिणे श्रीयमः पातु क्लीं हं ऐं हं हर्षौ नमः। निरते निरतिः पातु आं ह्रीं क्रों क्रों नमो नमः। पश्चिमे वर्णः पातु श्रीं ह्रीं क्लीं फट् हर्षौ नमः। वायुर्मे पातु वायव्ये ह्रूं ह्रीं श्रीं ह्रस्वे नमो नमः। उत्तरे धनदः पातु श्रीं ह्रीं श्रीं ह्रीं धनेश्वरः। ईशान्ये पातु मां देवो ह्रौं ह्रीं जुं सः सदाशिवः। प्रपन्न पारिजाताय स्वाहा मां पातु ईश्वरः। ऊर्ध्वं मे सर्वदा पातु गं ग्लौं किं ह्रसौ नमो नमः। अनन्ताय नमः स्वाहा अधस्तादिशि रक्षतु। पूर्वे मां गणपः पातु दक्षिणे क्षेत्रपालकः। पश्चिमे पातु मां दुर्गा ऐं ह्रीं क्लीं चण्डिका शिवा। उत्तरे बटुकः पातु ह्रीं वं वं बटुकः शिवः। स्वाहा सर्वार्थसिद्धिश्च दायको विश्वनायकः। पुनः पूर्वे च मां पातु श्रीमानसिद्भैरवः। आग्नेयायां पातु नो ह्रीं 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 क्रों क्रों रुरुभैरवः। दक्षिणे पातु मां क्रों क्रों ह्रीं ह्रीं मे चण्डभैरवः। नैऋत्ये पातु मां ह्रीं ह्रूं ह्रौं ह्रौं ह्रीं ह्रसो नमो नमः। स्वाहा मे सर्वभूतात्मा पातु मां क्रोधभैरव। पश्चिमे ईश्वरः पातु क्लीं क्लीं उत्मत्तभैरवः। वायव्ये पातु मां ह्रीं क्लीं कपाली कमलेक्षण। उत्तरे पातु मां देवो ह्रीं ह्रीं भीषणभैरवः। ईशान्ये पातु मां देवः क्लीं ह्रीं संहारभैरव। ऊर्ध्वमे पातु देवेश श्रीसम्मोहनभैरव।
अधस्ताद्वटुकः पातु सर्वतः कालभैरवः। इतीदं कवचं दिव्यं ब्रह्मविद्याकलेवरं गोपनीयं प्रयत्नेन यदिच्छेदात्मनः सुखं। कवचस्य च दिव्यस्य सहस्रावर्तनान्नरः देवतादर्शनं सद्यो लभते न विचारण। श्रीगणपति अथर्वशीर्षां हरिः ॐ। नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वां साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अवक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्यम् औपश्चात्तात् औपुरस्तात् औत्तरात्तात् औदक्षिणात्तात् अवचोर्ध्वातात् अवाधरातात् सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं तत्तु जायते सर्वं जगदिदं त्वत्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति। त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं वस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं। त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वं मिन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवः स्वरूं। गणादीन् पूर्वमुच्चार्य वर्णादिस्तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितां तारेण रुद्धम् एतत्तौ मनुष्यरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारः शान्तरूपम् बिन्दरुत्तररूपम् नादः सन्धानं संहिता सन्धिः सहसा गणेश विद्या गणकऋषिः निसृग्गायत्री छन्दः गणपतिर्देवता। ॐ गं गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रदं च वरदं हस्त्रैर्बिभ्राणमूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च श्रेष्ठादो प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते सुलम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमः। एतदथर्वशीर्षां योधीति ब्रह्मभूयाय कल्पते स सर्वविघ्नैर्न बाध्यते स सर्वतः सुखमेधते स पञ्चमहापापात् प्रमुच्यते सायमधीयानो दिवसकृतं पापं नाशयति प्रातर्धीयानो रात्रे कृतं पापं नाशयति सायं प्रातः प्रयुञ्जानो अपापो भवति सर्वत्राधीयानो अपिघ्नो भवति धर्म अर्थ काम मोक्षं च विन्दति। इदम् अथर्वशीर्षमशिष्याय न देयम्
यो यदि मोहात् दास्यते स पापीयान् भवति सहस्रावर्तनात् यं यं कामधीते तं तमनेन साधयेत् अनेन गणपतिर्विषिञ्चति स वाग्मी भवति चतुर्थामनुस्नान् जपति स विद्यावान् भवति इत्याधर्वणवाक्यं ब्रह्माद्यावरणं विद्यान् न बिभेति कदाचनेति यो दुर्वान् कुरेर्यजति स वै श्रवणोपमो भवति यो लाजेर्यजति स यशोवान् भवति स मेधावान् भवति यो मोदकसहस्रेण यजति स वाञ्छितफलमवाप्नोति यः साध्यसमिद्भिर्यजति स सर्वं लभते स सर्वं लभते अष्टौ ब्राह्मणान् सम्यग्राहीत्वा सूर्यवर्चस्वी भवति सूर्यग्रहे महानद्यां प्रतिमासन्निधौ वा जपत्वा सिद्धमन्त्रो भवति महाविघ्नात् प्रमुच्यते महादोषात् प्रमुच्यते स सर्वविद् भवति स सर्वविद् भवति य एवं वेद इत्युपनिषद। ॐ ओंकारो मे शिरः पातु श्रींकारः पातु भालकम् ह्रीं बीजं मे ललाटे व्यात् क्लीं बीजं भ्रूयुगं मम ग्लौं बीजं नेत्रयो पातु गं बीजं पातु नासिकां गं बीजं मुखपद्मे व्यात् महासिद्धिफलप्रदम् णकारो दन्तयोः पातु वकारो लम्बिकां मम तकारः पातु मे तालुर् यकार ओष्ठयोर्मम वकारः कण्ठदेशे व्यात् णकारश्चोपकण्ठके द्वितीयस्तु वकारो मे हृदयं पातु सर्वदा रकारस्तु द्वितीयो वै उभौ पार्श्वौ सदा मम दकार उदरे पातु सकारो नाभिमण्डले वरकारः पातु मे लिङ्गं जकारः पातु गुह्यके नकारः पातु मे जङ्घे मेकारो जानयोर्द्वयोः वकारः पातु मे गुल्फौ सकारः पादयोर्द्वयोः माकारास्तु सदा पातु दक्षपादाङ्गुलीषु च नकारस्तु सदा पातु वामपादाङ्गुलीषु च यकारो मे सदा पातु दक्षपादतले तथा स्वाकारो ब्रह्मरूपाख्यो वामपादतले तथा हाकारः सर्वदा पातु सर्वाङ्गे गणपः प्रभुः पूर्वे मां पातु श्रीरुद्रः श्रीं ह्रीं क्लीं फट् कलाधरः आग्नेयं मे सदा पातु ह्रीं श्रीं क्लीं लोकमोहन दक्षिणे श्रीयमः पातु क्लीं हं ऐं हं ह्रचौ नमः निरते निरतिः पातु आं ह्रीं क्रों क्रों नमो नमः पश्चिमे वर्णः पातु श्रीं ह्रीं क्लीं फट् हर्षौ नमः वायुर्मे पातु वायव्ये ह्रूं ह्रीं श्रीं ह्रस्वे नमो नमः उत्तरे धनदः पातु श्रीं ह्रीं श्रीं ह्रीं धनेश्वरः ईशान्ये पातु मां देवो ह्रौं ह्रीं जुं सः सदाशिवः प्रपन्नपारिजाताय स्वाहा मां पातु ईश्वरः ऊर्ध्वं मे सर्वदा पातु गं ग्लौं किं ह्रसौ नमो नमः अनन्ताय नमः स्वाहा अधस्तादिशि रक्षतु पूर्वे मां गणपः पातु दक्षिणे क्षेत्रपालकः पश्चिमे पातु मां दुर्गा ऐं ह्रीं क्लीं चण्डिका शिवा उत्तरे बटुकः पातु ह्रीं वं वं बटुकः शिवः स्वाहा सर्वार्थसिद्धिश्च दायको विश्वनायकः पुनः पूर्वे च मां पातु श्रीमानसिद्भैरवः आग्नेयायां पातु नो ह्रीं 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 क्रों क्रों रुरुभैरवः दक्षिणे पातु मां क्रों क्रों ह्रीं ह्रीं मे चण्डभैरवः नैऋत्ये पातु मां ह्रीं ह्रूं ह्रौं ह्रौं ह्रीं ह्रसो नमो नमः
स्वाहा मे सर्वभूतात्मा पातु मां क्रोधभैरव। पश्य मे ईश्वरः पातु क्रीं क्लीं उत्मत्तभैरवः। वायव्ये पातु मां ह्रीं क्लीं कपाली कमलेक्षण। उत्तरे पातु मां देवो ह्रीं ह्रीं भीषणभैरवः। ईशान्ये पातु मां देवः क्लीं ह्रीं संहारभैरव। ऊर्ध्वमे पातु देवेश श्रीसम्मोहनभैरव। अधस्ताद्वटुकः पातु सर्वतः कालभैरवः। इति इदं कवचं दिव्यं ब्रह्मविद्याकलेवरं गोपनीयं प्रयत्नेन यदिच्छेदात्मनः सुखं। कवचस्य च दिव्यस्य सहस्रावर्तनान्नरः देवता दर्शनं सद्यो लभते न विचारण। श्री गणपति अथर्वशीर्षां हरि ओम। नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि। त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि। त्वां साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि। अवत्वं माम् अवक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्यम् औपश्चात्तात् औपुरस्तात् औत्तरात्तात् औदक्षिणात्तात् अवचोर्ध्वातात् अवाधरातात् सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः। त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि। त्वं ज्ञानमयो विज्ञानमयोऽसि। सर्वं जगदिदं तत्तु जायते सर्वं जगदिदं त्वत्तिष्ठति। सर्वं जगदिदं त्वयि लयमेष्यति। सर्वं जगदिदं त्वयि प्रत्येति। त्वं भूमिरापो नलो नीलो नभः। त्वं चत्वारि वाक्पदानि। त्वं गुणत्रयातीतः। त्वं वस्थात्रयातीतः। त्वं देहत्रयातीतः। त्वं कालत्रयातीतः। त्वं मूलाधारस्थितोऽसि नित्यं। त्वं शक्तित्रयात्मकः। त्वां योगिनो ध्यायन्ति नित्यं। त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वं मिन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवः स्वरूं। गणादीन् पूर्वमुच्चार्य वर्णादिस्तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितां तारेण रुद्धम्। एतत्तौ मनुष्यरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारः शान्तरूपम् बिन्दुरुत्तररूपम्। नादः सन्धानं संहिता सन्धिः सहसा गणेश विद्या गणक ऋषिः। निसृक् गायत्री छन्दः गणपतिर्देवता। ॐ गं गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रदं च वरदं हस्त्रैर्बिभ्राणमूषकध्वजं रक्तं लम्बोदरं शूर्प कर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम्। आविर्भूतं च श्रेष्ठादो प्रकृतेः पुरुषात् परम्। एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः। प्रमथपतये नमस्ते सुलम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमः। एतदथर्वशीर्षां योधीति ब्रह्मभूयाय कल्पते
स सर्वविघ्नैर्न बाध्यते स सर्वतः सुखमेधते स पञ्चमहापापात् प्रमुच्यते सायमधियानुदिवसकृतं पापं नाशयति प्रातर्धियानुरात्रे कृतं पापं नाशयति सायं प्रातः प्रयुञ्जानु अपापो भवति सर्वत्राधियानु अपिघ्नो भवति धर्म अर्थ काम मोक्षं च विन्दति इदम् अथर्वशीर्षमशिष्याय न देयम् यो यदि मोहाद्दास्यति स पापीयान् भवति सहस्रावर्तनात् यं यं कामधीते तं तमनेन साधयेत् अनेन गणपतिर्विषिञ्चति स वाग्मी भवति चतुर्थामनुष्णान् जपति स विद्यावान् भवति इत्याधर्वणवाक्यं ब्रह्माद्यावरणं विद्यान् न बिभेति कदाचनेति यो दुर्वान् कुरेर्यजति स वै श्रवणोपमो भवति यो लाजेर्यजति स यशोवान् भवति स मेधावान् भवति यो मोदकसहस्रेण यजति स वाञ्छितफलमवाप्नोति यः साज्य समिद्भिर्यजति स सर्वं लभते अष्टौ ब्राह्मणान् सम्यग्राहीत्वा सूर्यवर्चस्वी भवति सूर्यग्रहे महानद्यां प्रतिमासन्निधौ वा जपत्वा सिद्धमन्त्रो भवति महाविघ्नात् प्रमुच्यते महादोषात् प्रमुच्यते सा सर्वविद् भवति एवं वेद इत्युपनिषद। ॐ ओंकारो मे शिरः पातु श्रींकारः पातु भालकम् ह्रीं बीजं मे ललाटे व्यात् क्लीं बीजं भ्रूयुगं मम ग्लौं बीजं नेत्रयो पातु गं बीजं पातु नासिकां गं बीजं मुखपद्मे व्यात् महासिद्धिफलप्रदम् णकारो दन्तयोः पातु वकारो लम्बिकां मम तकारः पातु मे तालुर् यकार ओष्ठयोर्मम वकारः कण्ठदेशे व्यात् णकारश्चोपकण्ठके द्वितीयस्तु वकारो मे हृदयं पातु सर्वदा रकारस्तु द्वितीयो वै उभौ पार्श्वौ सदा मम दकार उदरे पातु सकारो नाभिमण्डले वरकारः पातु मे लिङ्गं जकारः पातु गुह्यके नकारः पातु मे जङ्घे मेकारो जानयोर्द्वयोः वकारः पातु मे गुल्फौ सकारः पादयोर्द्वयोः माकारास्तु सदा पातु दक्षपादाङ्गुलीषु च नकारस्तु सदा पातु वामपादाङ्गुलीषु च यकारो मे सदा पातु दक्षपादतले तथा स्वाकारो ब्रह्मरूपाख्यो वामपादतले तथा हाकारः सर्वदा पातु सर्वाङ्गे गणपः प्रभुः पूर्वे मां पातु श्रीरुद्रः श्रीं ह्रीं क्लीं फट् कलाधरः आग्नेयं मे सदा पातु ह्रीं श्रीं क्लीं लोकमोहन दक्षिणे श्रीयमः पातु क्लीं हं ऐं हं हर्षौ नमः निरते निरतिः पातु आं ह्रीं क्रों क्रों नमो नमः पश्चिमे वर्णः पातु श्रीं ह्रीं क्लीं फट् हर्षौ नमः वायुर्मे पातु वायव्ये ह्रूं ह्रीं श्रीं ह्रस्वे नमो नमः उत्तरे धनदः पातु श्रीं ह्रीं श्रीं ह्रीं धनेश्वरः ईशान्ये पातु मां देवो ह्रौं ह्रीं जुं सः सदाशिवः प्रपन्नपारिजाताय स्वाहा मां पातु ईश्वरः ऊर्ध्वं मे सर्वदा पातु गं ग्लौं किं ह्रसौ नमो नमः अनन्ताय नमः स्वाहा अधस्तादिशि रक्षतु पूर्वे मां गणपः पातु दक्षिणे क्षेत्रपालकः पश्चिमे पातु मां दुर्गा ऐं ह्रीं क्लीं चण्डिका शिवा उत्तरे बटुकः पातु ह्रीं वं वं बटुकः शिवः
स्वाहा सर्वार्थसिद्धिश्च दायको विश्वनायकः पुनः पूर्वे च मां पातु श्रीमानसिद्भैरवः आग्नेयायां पातु नो ह्रीं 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 क्रों क्रों रुरुभैरवः दक्षिणे पातु मां क्रों क्रों ह्रीं ह्रीं मे चण्डभैरवः नैऋत्ये पातु मां ह्रीं ह्रूं ह्रौं ह्रौं ह्रीं ह्रसो नमो नमः स्वाहा मे सर्वभूतात्मा पातु मां क्रोधभैरव पश्चिमे ईश्वरः पातु क्लीं क्लीं उन्मत्तभैरवः वायव्ये पातु मां ह्रीं क्लीं कपाली कमलेक्षण उत्तरे पातु मां देवो ह्रीं ह्रीं भीषणभैरवः ईशान्ये पातु मां देवः क्लीं ह्रीं संहारभैरव ऊर्ध्वमे पातु देवेश श्रीसम्मोहनभैरव अधस्ताद्वटुकः पातु सर्वतः कालभैरवः इति इदं कवचं दिव्यं ब्रह्मविद्याकलेवरं गोपनीयं प्रयत्नेन यदिच्छेदात्मनः सुखं कवचस्य च दिव्यस्य सहस्रावर्तनान्नरः देवतादर्शनं सद्यो लभते न विचारण। श्री गणपति अथर्वशीर्षां हरि ओम नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वां साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अवक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्यम् औपश्चात्तात् औपुरस्तात् औत्तरात्तात् औदक्षिणात्तात् अवचोर्ध्वातात् अवाधरातात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं तत्तु जायते सर्वं जगदिदं तत्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं वस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वं मिन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवः स्वरूं गणादीन् पुरमुच्चार्य वर्णादिस्तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितां तारेण रुद्धम् एतत्तौ मनुष्यरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारः शान्तरूपं बिन्दरुत्तररूपं नादः सन्धानं संहिता सन्धिः सहसा गणेशविद्या गणकऋषिः निसृग्गायत्री छन्दः गणपतिर्देवता ॐ गं गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रदं च वरदं हस्त्रैर्बिभ्राणमूषकध्वजं रक्तं लम्बोदरं शूर्प कर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं
जगत्कारणमच्युतम् आविर्भूतं च श्रेष्ठादो प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते सुलम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमः। एतदथर्वशीर्षां योधीति ब्रह्म भूयाय कल्पते स सर्वविघ्नैर्न बाध्यते स सर्वतः सुखमेधते स पञ्चमहापापात् प्रमुच्यते सायमधीयानु दिवसकृतं पापं नाशयति प्रातर्धीयानु रात्रे कृतं पापं नाशयति सायं प्रातः प्रयुञ्जानु अपापो भवति सर्वत्राधीयानु अपिघ्नो भवति धर्म अर्थ काम मोक्षं च विन्दति। इदम् अथर्वशीर्षमशिष्याय न देयम् यो यदि मोहात् दास्यते स पापीयान् भवति सहस्रावर्तनात् यं यं कामधीते तं तमनेन साधयेत् अनेन गणपतिर्विषिञ्चति स वाग्मी भवति चतुर्थामनुष्णान् जपति स विद्यावान् भवति इत्याधर्वणवाक्यं ब्रह्माद्यावरणं विद्यान् न बिभेति कदाचनेति यो दुर्वान् कुरेर्यजति स वै श्रवणोपमो भवति यो लाजेर्यजति स यशोवान् भवति स मेधावान् भवति यो मोदकसहस्रेण यजति स वाञ्छितफलमवाप्नोति यः साध्यसमिद्भिर्यजति स सर्वं लभते स सर्वं लभते। अष्टौ ब्राह्मणान् सम्यग्राहीत्वा सूर्यवर्चस्वी भवति सूर्यग्रहे महानद्यां प्रतिमासन्निधौ वा जपत्वा सिद्धमन्त्रो भवति महाविघ्नात् प्रमुच्यते महादोषात् प्रमुच्यते सा सर्वविद् भवति सा सर्वविद् भवति य एवं वेद इत्युपनिषद्। ॐ ओंकारो मे शिरः पातु श्रींकारः पातु भालकम् ह्रीं बीजं मे ललाटे व्यात् क्लीं बीजं भ्रूयुगं मम ग्लौं बीजं नेत्रयो पातु गं बीजं पातु नासिकां गं बीजं मुखपद्मे व्यात् महासिद्धिफलप्रदम् णकारो दन्तयोः पातु वकारो लम्बिकां मम तकारः पातु मे तालुर् यकार ओष्ठयोर्मम वकारः कण्ठदेशे व्यात् णकारश्चोपकण्ठके द्वितीयस्तु वकारो मे हृदयं पातु सर्वदा रकारस्तु द्वितीयो वै उभौ पार्श्वौ सदा मम दकार उदरे पातु सकारो नाभिमण्डले वरकारः पातु मे लिङ्गं जकारः पातु गुह्यके नकारः पातु मे जङ्घे मेकारो जानयोर्द्वयोः वकारः पातु मे गुल्फौ सकारः पादयोर्द्वयोः माकारास्तु सदा पातु दक्षपादाङ्गुलीषु च नकारस्तु सदा पातु वामपादाङ्गुलीषु च यकारो मे सदा पातु दक्षपादतले तथा स्वाकारो ब्रह्मरूपाख्यो वामपादतले तथा हाकारः सर्वदा पातु सर्वाङ्गे गणपः प्रभुः पूर्वे मां पातु श्रीरुद्रः श्रीं ह्रीं क्लीं फट् कलाधरः आग्नेयं मे सदा पातु ह्रीं श्रीं क्लीं लोकमोहन दक्षिणे श्रीयमः पातु क्लीं हं ऐं हं हर्षौ नमः निरते निरतिः पातु आं ह्रीं क्रों क्रों नमो नमः पश्चिमे वर्णः पातु श्रीं ह्रीं क्लीं फट् हर्षौ नमः वायुर्मे पातु वायव्ये ह्रूं ह्रीं श्रीं ह्रस्वे नमो नमः उत्तरे धनदः पातु श्रीं ह्रीं श्रीं ह्रीं धनेश्वरः ईशान्ये पातु मां देवो ह्रौं ह्रीं जुं सः सदाशिवः प्रपन्नपारिजाताय
स्वाहा मां पातु ईश्वरः ऊर्ध्वं मे सर्वदा पातु गं ग्लौं किं ह्सौः नमो नमः अनन्ताय नमः स्वाहा अधस्तादिशि रक्षतु पूर्वे मां गणपः पातु दक्षिणे क्षेत्रपालकः पश्चिमे पातु मां दुर्गा ऐं ह्रीं क्लीं चण्डिका शिवा उत्तरे बटुकः पातु ह्रीं वं वं बटुकः शिवः स्वाहा सर्वार्थसिद्धिश्च दायको विश्वनायकः पुनः पूर्वे च मां पातु श्रीमानसिद्धभैरवः आग्नेयायां पातु नो ह्रीं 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 क्लौं क्लौं रुरुभैरवः दक्षिणे पातु मां क्लौं क्लौं ह्रीं ह्रीं मे चण्डभैरवः नैऋत्ये पातु मां ह्रीं ह्रूं ह्रौं ह्रौं ह्रीं ह्सौः नमो नमः स्वाहा मे सर्वभूतात्मा पातु मां क्रोधभैरव पश्चिमे ईश्वरः पातु क्लीं क्लीं उत्मत्तभैरवः वायव्ये पातु मां ह्रीं क्लीं कपाली कमलेक्षण उत्तरे पातु मां देवो ह्रीं ह्रीं भीषणभैरवः ईशान्ये पातु मां देवः क्लीं ह्रीं संहारभैरव ऊर्ध्वमे पातु देवेश श्रीसम्मोहनभैरव अधस्ताद्बटुकः पातु सर्वतः कालभैरवः इतीदं कवचं दिव्यं ब्रह्मविद्याकलेवरं गोपनीयं प्रयत्नेन यदिच्छेदात्मनः सुखं कवचस्य च दिव्यस्य सहस्रावर्तनान्नरः देवतादर्शनं सद्यो लभते न विचारण श्रीगणपति अथर्वशीर्षां हरिः ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वां साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अवक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्यम् औपश्चात्तात् औपुरस्तात् औत्तरात्तात् औदक्षिणात्तात् अवचोर्ध्वातात् अवाधरातात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं तत्तु जायते सर्वं जगदिदं त्वत्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं वस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वं मिन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवः स्वरूं गणादीन् पुरमुच्चार्य वर्णादिस्तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितां तारेण रुद्धम् एतत्तौ मनुष्यरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारः शान्तरूपं बिन्दरुत्तररूपं नादः सन्धानं संहिता सन्धिः सहसा गणेशविद्या गणकऋषिः निसृग्गायत्री छन्दः गणपतिर्देवता
ॐ गङ्गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रदं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च श्रेष्ठादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः। प्रमथपतये नमस्ते सुलम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमः। एतदथर्वशीर्षां योधीति ब्रह्मभूयाय कल्पते स सर्वविघ्नैर्न बाध्यते स सर्वतः सुखमेधते स पञ्चमहापापात् प्रमुच्यते सायमधीयानु दिवसकृतं पापं नाशयति प्रातर्धीयानु रात्रे कृतं पापं नाशयति सायं प्रातः प्रयुञ्जानु अपापो भवति सर्वत्राधीयानु अपिघ्नो भवति धर्म अर्थ काम मोक्षं च विन्दति। इदम् अथर्वशीर्षमशिष्याय न देयम् यो यदि मोहात् दास्यति स पापीयान् भवति सहस्रावर्तनात् यं यं कामधीते तं तमनेन साधयेत् अनेन गणपतिर्विषिञ्चति स वाग्मी भवति चतुर्थामनुष्णान् जपति स विद्यावान् भवति इत्याधर्वणवाक्यम्। ब्रह्माद्यावरणं विद्यान् न बिभेति कदाचनेति यो दुर्वान् कुरेर्यजति स वै श्रवणोपमो भवति यो लाजेर्यजति स यशोवान् भवति स मेधावान् भवति यो मोदकसहस्रेण यजति स वाञ्छितफलमवाप्नोति यः साध्यसमिद्भिर्यजति स सर्वं लभते स सर्वं लभते। अष्टौ ब्राह्मणान् सम्यग्राहीत्वा सूर्यवर्चस्वी भवति सूर्यग्रहे महानद्यां प्रतिमासन्निधौ वा जपत्वा सिद्धमन्त्रो भवति महाविघ्नात् प्रमुच्यते महादोषात् प्रमुच्यते सा सर्वविद् भवति सा सर्वविद् भवति एवं वेद इत्युपनिषद।